नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं पञ्चदश सर्गः। पञ्चवटी पर्णशाला। ततः पञ्चवटीं गत्वा नानाव्यालमृगायताम् उवाच भ्रातरं रामः सौमित्रीं दीप्ततेजसम् आगदास्म यदोद्दिष्टं यं देशं मुनिरब्रवीत् अयं पञ्चवटी देशः सौम्यपुष्पितपादपः सर्वदच्चार्यतां दृष्टिः कानने निपुणो ह्यसि आश्रमः कतरस्मिन्नः देशे भवति सम्मतः रमते यत्र वैदेही त्वम् अहं चैव लक्ष्मण तादृशो दृश्यतां देशः सन्निकृष्टजलाशयः वनरामन्यकं यत्र जलरामन्यकं तथा सन्निकृष्टं च यत्र स्यात् समित्पुष्पकुशोदकम् एवमुक्तस्तु रामेण लक्ष्मणः संयताञ्जलिः सीता समक्षं काकुत्स्थम् इदं वचनमब्रवीत् परवानस्मि काकुत्स्थ त्वयि वर्षशतं स्थिते स्वयं तु रुचिरे देशे क्रियतामिति मां वद। सप्रीतस्तेन वाक्येन लक्ष्मणस्य महात्मनः विमृशन् रोचयामास देशं सर्वगुणान्वितं सतं रुचिरमाक्रम्य देशमाश्रमकर्मणि हस्तौ गृहीत्वा हस्तेन रामसौमित्रीमब्रवीत् अयं देशसमः श्रीमान् पुष्पितैस्तरुभिर्वृतः इहाश्रमपदं सौम्य यथावत् कर्तुमर्हसि इयमादित्यसङ्काशैः पद्मैः सुरभिगन्धिभिः अदूरे दृश्यते रम्या पद्मिनी पद्मशोभिताम् यदाख्यातमगस्त्येन मुनिना भावितात्मना इयं गोदावरी रम्या पुष्पितैस्तरुभिर्वृतां हंसकारण्डवाकीर्णा चक्रवाकोपशोभितां नादिदुरे न चासन्ने मृगयूथनिपीडितां मयूरनादिता रम्याः प्रांशवो बहुकन्दराः दृश्यन्ते गिरयः सौम्य पुल्लैस्तरुभिरावृताः सौवर्णैराजतैस्ताम्रैः देशे देशे च धातुभिः गवाक्षिता इवा बान्धि गजा परमभक्तिभिः सालैस्तालैस्तमालैश्च गर्जुरपणसाम्रकैः नीवारैस्तिनिशैश्चैव पुण्णाकैश्चोभशोभिताः चूतैरशोकैस्तिलकैः चम्बकैकेतकैरपि पुष्पगुल्मलतोपेतैः तैस्तैस्तरुभिरावृताः चन्दनैस्यन्दनैर्नीपैः पणसैर्लिकुचैरपि तवाश्वकर्णकदिरैः शमीकिं शुकपाटलैः इदं पुण्यमितं मेद्यम् इदं बहुमृगद्विजम् इह वक्ष्याम सौमित्रे सार्धमेतेन पक्षिणा एवमुक्तस्तु रामेण लक्ष्मणः परवीरः अचिरेणाश्रमं भ्रातुः चकार सुमहाबलः पर्णशालां सुविपुलां तत्र सङ्गादमृत्तिकां सुस्तम्भामस्करैर्दीर्घैः कृतवंशां सुशोभनां शमीशाकाभिरास्तीर्णां दृढपाशावपाशितां कुशकाशशरैपर्णैः सुपरिच्छादितां ततां समीकृततलां रम्यां चकार लघुविक्रमः निवासं राघवस्यार्थे प्रेक्षणीयमनुत्तमं सगद्वा लक्ष्मणः श्रीमान् नदीं गोदावरीं तथा स्नात्वा पद्मानि चादाय सफलः पुनरागतः ततः पुष्पबलिं कृत्वा शान्तिं च स यदाविधि दर्शयामास रामाय तदाश्रमपदं कृतं सतं दृष्ट्वा कृतं सौम्यम् आश्रमं सह सीतया राघवपर्णशालायां
हर्षमाहारयद्भृशं सुसंहृष्टपरिष्वज्य बाहुभ्यां लक्ष्मणं तदा अधिस्निग्धं च गाढं च वचनं चेदमब्रवीन् प्रीतोऽस्मि ते महत्कर्म त्वया कृतमिदं प्रभो प्रेतेयो यन्निमित्तं ते परिष्वङ्गो मया कृतः भावज्ञेन कृतज्ञेन धर्मज्ञेन च लक्ष्मण त्वया पुत्रेण धर्मात्मा न संवृत्तपिता मम एवं लक्ष्मणमुक्त्वा तु राघवो लक्ष्मीवर्धनं तस्मिन् देशे बहुफले न्यवसत्सु सुखं वशीं कञ्चित् कालं स धर्मात्मा सीतया लक्ष्मणेन च अन्वास्यमानो न्यवसद् स्वर्गलोके यतामरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे पञ्चवटी पर्णशाला नाम 15 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।